अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। अद्य प्रभृति प्रारभते रूस देशस्य राष्ट्रपतेः व्लादिमीर पुतिन इत्येतस्य भारतयात्रा। भारत रूस वार्षिक शिखर सम्मेलने भवेत् असौ सम्मिलितः। उभयोः देशयोः मध्ये महत्वपूर्णेषु सन्धिपत्रेषु सहमतिपरा आशा। राष्ट्रीय सुरक्षायाम् अथ लोकस्वास्थ्ये जायमानं व्ययसम्बद्धं विधेयकमधिकृत्य अद्य लोकसभायां समाचर्येत चर्चा। राज्यसभायां तावत् उपस्थापितानि भवेयुः विभिन्न विभागैः सम्बद्धानां संसदीय स्थायी समितीनां प्रतिवेदनानि। एकः देशः एकं निर्वाचनम् इत्येतस्मिन् निर्वाचनसम्बद्धे विधेयके अद्य स्यात् जेपीसी इत्येतस्याः संयुक्त संसदीय समितेः महत्वपूर्णा मन्त्रणा। पीपी चौधरी इत्येतस्य अध्यक्षतायां सम्बद्धैः पक्षैः समं भवेत् विचारः। नौसेना दिवसस्य पूर्वसन्ध्यायां तिरुवनन्तपुरं स्थले अवलोकितं गता भारतस्य सामुद्रिक शक्तिः। गतशताब्द्याः एकसप्ततितमस्य विशेषाभियानस्य ऑपरेशन ट्राइडेंट इत्येतस्य सफलतायाः परिपालितं गतः उत्साहपरः समारोहः। क्रीडावार्तायां भारत दक्षिणाफ्रीका देशयोः मध्ये T20 सीरीज इत्येतस्यै क्रिकेट प्रतियोगितायै भारतीय क्रिकेट वृन्दस्य जाता घोषणा। शुभमन गिल हार्दिक पांड्या इत्येतयोः दले प्रत्यावर्तनं। डिसेम्बर मासस्य 9 दिनाङ्के कटक क्रीडाङ्गणे भविष्यति प्रथमा स्पर्धा। साम्प्रतं वार्ताः विस्तरेण। रष्या देशस्य राष्ट्रपतिः व्लादिमीर पुतिन इत्यसौ 23 क्रमिके भारत रष्या वार्षिक शिखर सम्मेलने सहभागितां कर्तुम् अद्य भारतम् आगच्छेत्। द्विदिवसीय यात्रावधौ राष्ट्रपतिः पुतिन इत्यसौ नवदिल्ल्यां प्रधानमन्त्रिणा नरेन्द्र मोदिना सह वार्तां कुर्यात्। उभावपि नेतारौ परस्परं हितार्थं क्षेत्रीय वैश्विक प्रकरणेषु विमर्शं कुर्याताम्। व्यापार अर्थव्यवस्था स्वास्थ्य सेवा शिक्षा संस्कृति जनसञ्चार माध्यमादि क्षेत्राणि समेत्य अनेकेषु सहमतिपत्रेषु हस्ताक्षराणि भवितुम् अर्हन्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या तावत् रष्या देशस्य राष्ट्रपतेः सम्मानने औपचारिकस्य स्वागतभोजस्य आयोजनमपि कुर्यात्। अवधातव्यं यत् एषा भारतयात्रा रष्या देशयोः द्विपक्षीय सम्बद्धानां प्रगतिसमीक्षायै विशिष्टा भवेत् इति। संसदः शीतकालिकसत्रस्य अद्य चतुर्थं दिनमस्ति। तावत् लोकसभायाम् अद्य राष्ट्रीय सुरक्षायाम् अथ लोकस्वास्थ्ये जायमाने व्ययसम्बद्धे विधेयके चर्चा समाचर्येत। तत्रैव राज्यसभायाम् अद्य विभिन्न विभागैः सम्बद्धानां संसदीय स्थायी समितीनां प्रतिवेदनानि उपस्थापितानि भवेयुः। एतेषु मन्त्रालयानां कार्यनिष्पादनपराणि योजनानां प्रगतिपराणि अर्थसङ्कल्पपत्रस्य उपयोगपराणि नीतिगत क्रियान्वयनपराणि अथ परिष्करणादिकानि च प्रतिवेदनानि सम्मिलितानि सन्ति। एकः देशः एकं निर्वाचनम् इत्याख्यं विधेयकम् आलक्ष्य संयुक्त संसदीय समितेः अद्य महत्वपूर्णम् उपवेशनं भवेत्। एतस्मिन् उपवेशने समितिसदस्याः विशेषज्ञैः सह सविस्तरं विचारविमर्शादिकं कुर्युः। एतेन सहैव लोकसभायाः राज्यगतानां विधानसभानां च निर्वाचनं युगपत् भवेत् इत्येतदर्थं विविधसम्भावनाः सम्बद्धानि प्राशासनिकसमाह्वानानि च चर्चितानि स्युः। युगपत् निर्वाचनायोजनस्य संवैधानिकपक्षे अपि अत्र क्रमे चर्चा जायेत इति आशास्यते। नौसेना दिवसस्य आचरणम् अद्य देशे जायते। नौसेना दिवसस्य पूर्वसन्ध्यायां तिरुवनन्तपुरम् इत्यत्र अवलोकितं गता भारतस्य सामुद्रिक शक्तिः। गतशताब्दस्य एकसप्ततितमस्य विशेषाभियानस्य ऑपरेशन ट्राइडेंट इत्येतस्य सफलतायाः उत्साहपरः समारोहः अत्रान्तरे परिपालितं गतः।
अन्ताराष्ट्रीय दिव्यांगजन दिवसावसरे नवदिल्ल्यां पर्पल बिल्डिंग सर्टिफिकेशन इत्याख्यायाः परियोजनायाः समारम्भः अभवत्। एषा हि स्वैच्छिक प्रमाणन योजना भवनानि प्रमाणितानि कुर्यात् यत् तानि सहायकोपकरणादिभिः संवलितानि सन्ति। दिव्यांगजनानां सुलभता अनुकूलता च तत्र भवेत् येन भवनेषु प्रवेशकाले अथवा विविध सुविधानां प्रयोगे ते कीदृशमपि समाह्वानं न सम्मुखीकुर्युः। परियोजनायाः उद्घाटनक्रमे केन्द्रीयमन्त्री नितिन गडकरी उक्तवान् यत् समाजे सर्वे अपि समानम् अवसरं सुविधाः च प्राप्नुयुः इत्येतत् अस्माकं सामाजिकं दायित्वम् अस्ति। असौ उक्तवान् यत् दिव्यांगजनेभ्यः यानि उपकरणानि स्युः तानि अन्ताराष्ट्रीयमानकानुगुणं निर्मितानि भवेयुः इति। समाज में संवेदनशीलता, सोशल सेंसिटिवनेस, सोशल कॉन्शियसनेस एंड सोशल रिस्पॉन्सिबिलिटी ये हम सबकी है और सबको बराबरी के अधिकार है। तो मुझे लगता है कि निश्चित रूप से आने वाले समय में इन सब बातों की सुविधाएं सभी दिव्यांगों के लिए हम उपलब्ध कराएं और आज का ये जो बिल्डिंग सर्टिफिकेशन स्कीम जो है ये निश्चित रूप से नीति आयोग से अनुरोध करूंगा कि वो इसका प्रारूप तैयार करके अगर आगे लाएंगे तो सभी डिपार्टमेंट उनको कोऑपरेट करेंगे ताकि दिव्यांगों को उनके ये मूलभूत अधिकार है वो जरूर प्राप्त होगा। और प्रधानमंत्री जी बार बार इस बारे में हम सबको कहते रहते हैं और विशेष रूप से आग्रही है। तो मुझे लगता है कि निश्चित रूप से आगे ये विषय बढ़ेगा। भारतीय ज्ञान परंपरायाः प्रचार प्रसारम् अभिलक्ष्य वेव्स इति वाइडर एसोसिएशन फॉर वैदिक स्टडीज इत्याख्या संस्था न केवलं देशे अपितु अधिविश्वम् अनेके कार्यक्रमान् आयोजयति। वैदिकं साहित्यम् अथ परम्पराणाम् अध्ययनम् उद्दिश्य स्थापिता एषा संस्था अद्य प्रभृति स्वीयं 29तमं सम्मेलनं समायोजयति। दिल्ली विश्वविद्यालयस्य मिरांडा हाउस महाविद्यालयेन समं सम्मिल्य समायोज्यमानस्य एतस्य त्रिदिनात्मकस्य सम्मेलनस्य विषयः अस्ति समसामयिके विश्वे शिक्षा नैतिकतायै च वैदिकज्ञानपरम्परायाः प्रासङ्गिकता इति। एतस्मिन् सम्मेलने अनेके विद्वांसः, गणमान्याः, प्राध्यापकाः, शोधार्थिनः, विद्यार्थिनः च सहभागितां समाचरिष्यन्ति अथ उक्तविषयमधिकृत्य पत्रवाचनपुरस्सरं समाजं वैदिकमार्गम् आश्रयितुं सम्प्रेरयिष्यन्ति। अध्यात्मनगर्यां काश्यां नातिचिरमेव वैदिकपरम्परायाः अद्भुतं दृश्यं नयनगोचरीभूतं यदा 19-वर्षदेशीयः युवा वैदिकसाधकः वेदमूर्तिः विक्रमादित्य देवव्रतः महेशुरेखे इत्येषः शुक्लयजुर्वेदस्य माध्यन्दिनशाखायाः दण्डक्रमपारायणं विनावरोधं सम्पूरितवान्। तदीयाम् एताम् उपलब्धिं प्रधानमन्त्री नरेन्द्र मोदी मोदमनसा प्रशंसितवान्। प्रधानमंत्री नरेन्द्र मोदी स्वीये सामाजिके सञ्जालपटले लिखितवान् यत् 19-वर्षदेशीयः देवव्रत महेशुरेखे इत्येतस्य उपलब्धिं श्रुत्वा मनः प्रफुल्लितं गतम्। तदीया एषा उपलब्धिः अस्माकं वंशानां कृते प्रेरणारूपा भविष्यति। भारतीय संस्कृतौ आस्थां सन्धारयन् प्रत्येकमपि जनः अवगम्य मोदमानसः भविष्यति यत् देवव्रतः शुक्लयजुर्वेदस्य माध्यन्दिनशाखायाः 200 मन्त्रसमन्वितं दण्डक्रमपारायणं 50 दिनेषु विनावरोधं सम्पूरितवान्। अत्र अनेकाः वैदिकऋचाः अथ पवित्रतमशब्दाः उल्लिखिताः सन्ति येषां तेन पूर्णशुद्धता पुरस्सरम् उच्चारणं सम्पादितम्। एषा उपलब्धिः अस्माकं गुरुपरम्परायाः सर्वोत्तमरूपा अस्ति। काशीनगर्याः सांसदरूपेण अहं गर्वम् अनुभवामि यत् एषा अद्भुतसाधना एतस्यामेव पवित्रधरायां सम्पन्नतं गता। तेषां परिवाराय सत्पुरुषेभ्यः, विद्वद्भ्यः अथ देशस्य तेभ्यः सकलेभ्यः संस्थानेभ्यः मदीयाः प्रणामाः, यैः एतस्यां तपस्यायां तस्मै सहयोगं प्रदत्तवन्तः। तत्रैव उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः, शीर्षनेतारः अथ अन्ये अपि अनेके गणमान्याः विद्वांसः देवव्रतमहेशस्य एताम् उपलब्धिम् अनुशंसितवन्तः। यूनां कृते तदीयाम् उपलब्धिं प्रेरणाप्रदां च प्रतिपादितवन्तः।
योगी आदित्यनाथः सामाजिके सञ्जालपटले एक्स् इत्यत्र लिखितवान् यत् महाराष्ट्रस्य 19-वर्षीयः युवा वैदिकसाधकः श्री देवव्रत महेश रेखे इत्येषः अद्वितीयसाधनापुरस्सरम् अथ अद्भुतस्मरणशक्त्या 200 वैदिकमन्त्रान् कण्ठस्थीकृत्य यादृशीम् अभूतपूर्वोपलब्धिम् अर्जितवान् सा हि खलु आध्यात्मिकजगतः कृते प्रेरणायाः नवदीपरूपा अस्ति। शुक्लयजुर्वेदस्य माध्यन्दिनशाखायाः दण्डक्रमपारायणं 50 दिनेषु अखण्डं शुद्धं पूर्णानुशासनपूर्वकं च असौ सम्पूरितवान् इति एतत् अस्माकं प्राचीनपरम्परायाः गुरुपरम्परायाः गौरवस्य पुनर्जागरणप्रतीकभूतम् अस्ति। मम कृते एषः विशेषरूपेण गर्वावहः विषयः अस्ति यत् एतत् वैदिकमनुष्ठानं पवित्रायां काशीनगर्याः एव दिव्यधरायां सम्पन्नताङ्गतम्। तदीयपरिवारस्य आचार्याणां सत्पुरुषाणां मनीषिणाम् अथ तासां सर्वासां संस्थानां सहृदयम् अभिनन्दनम्, येषां सहयोगेन एषा तपस्या सिद्धित्वं प्राप्ता। देवव्रत भवदीया एषा उपलब्धिः भविष्ये वंशानुक्रमस्य कृते प्रेरणायाः प्रकाशस्तम्भरूपेण भवेत् इति मङ्गलकामनापुरस्सरं हार्दिकवर्धापनम्। तावत् देवव्रतस्य वैदिकं तपस्यापरम् अनुष्ठानं प्रशंसन् काशीरत्नविभूषितः डॉक्टर दिव्यचेतनः ब्रह्मचारी देवव्रतस्य दण्डक्रमपारायणं देशाय गौरवावहं प्रेरणाप्रदं च प्रतिपादितवान्। महेश रेखे आत्मजः देवव्रत रेखे महोदयः मध्यान्दिनी शाखां कण्ठे धारित्वा तस्य दण्डक्रमः तेन पाठः कृतः। तेन सर्वेपि अस्मदीयाः भारतीयाः सनातनधर्मपरायणाः संस्कृतभाषानुरागिणाः छात्राश्च प्रेरका भवन्ति। अत्यन्त अल्पीयसि वयसि तेन इदं यदनुष्ठितं तदस्माकं कृते सौभाग्याय छात्राणां कृते प्रेरणास्पदं वर्तते। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।